કવર આપણે પહેલા અહીંયા ના હોય તો નહીં તો હોય તો Yeah, Mike is over. No, that. Yeah, take it from here. બીજા આની સીટ આપણે લઈ આવી પડશે ને બેસવાની પાછળ ના ના આપણે સીટ પાછળ ના મને નહીં જો ચાલશે મને નહીં જોઈએ મને બેસતા ફાવે તો એના બોલે બેસતા ફાવે પેલા અમે લોકો સીટ ગ્રાઉન્ડ કરી તમે છે યા બરાબર છે યા એને બેસતા મમ્મી કે આપણે બેસતા ફાવે છે આમાં મને નહીં જોતી હા હું નહીં લો બીકોઝ મારું છે મને ઉના છે ને કેમ કે ના એને પૂજામાં વાત કરે બેસતા ફાવે ને આ બાજુ છે મમ્મી મારું હા કઈ વાંધો નહીં કઈ વાંધો નહીં બીજા બાજુ જતી રહે India was very. Hello. આવે છે એમાં થોડા બેકિંગ આપો ને યા આપો અહીંયા છે બધું everything is ready. Yeah. બીજા બી લીધા એ તો બેસો ને હંસાબેન આપશે ને છે છે મને આ થોડો આપણે ફ્લાવર્સ ત્યાં Already phone goes to voicemail. ફ્લાવર પેટલ્સ So, ફ્લાવર પેટલ્સ અહીંયા તમે બી લઈ લો. તમને પ્લેટમાં હા પ્લેટમાં મૂકી દે લો તમે થોડા લઈ ગયા તમે દોરો જોજો પેલો દોરો લઈ લેજો મમ્મી તમે ખાવશે બરાબર છે તમે બેસી જાઓ એક વખત બેસી જાઓ એટલે હવે ફ્લાવર ના આ પ્લેટમાં મૂકી દો હા સુંદર આ ફોનમાં ફોન કરે એનું નક્કી નથી એક એપલ યા બનાના છોડીને કોઈ બીજા ફ્રૂટ આપો. હા આપું મારે મમ્મી બે ત્રણ આપો લો થોડો ફ્લાવર કાઢી પાછો લો અમે આમાં બે ત્રણ આપો બસ તો પાવા ના આવે છે નો ધ લાસ્ટ વન ઓકે Allah. ગણપતિને આપો છે. લાવ આ કલસારી મને આપો.
नारियल शुरू करिए नारायण माचिस તમારે તમે ઘેરથી ભગવાન લેતા આવ્યા છો કે શું છે? ના એ ગણેશ લાય નહીં ને? છે એમની પાસે ગણપતિ છે આ ગણેશ છે ગણપતિ છે. હજી લાવો સત્યાવીસ તમારી બી કઈ ઘેરની ભગવાન છે? ના એ તામ કોપર વાળી જે બિગર પ્લેટ છે ને આમાં ઓકે એટલે ભૂત ધરાવે તો ભૂત હોવા છે ધરાવજો જય શ્રી કૃષ્ણ ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वजः मंगलम पुंडरीकाक्ष मंगलाय सर्व मंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायण। हेलो हेलो चलो आज बहु पुण्य नो दिवस शरद पूनम शरद पूर्णिमा पहला पूजानी थाળી चेक કરી લો તમારા પાસે પૂજાની થાળીમાં 6 કપ હોય ચોખા કંકુ હળદર સિંદૂર અબીર ગુલાલ મિસિંગ છે અમારે ગુલાલ મિસિંગ છે પછી ગુલાલ અહીંયાથી મેં તમે આપીશ પછી ફૂલની પાંખડી નાગરવેલના પાન 3 ફ્રૂટ પંચામૃતનો કપ કલશનો લોટા નારિયેળ નાગરવેલનો પાન કોઈના પાસે એક્સ્ટ્રા તુલસાજી હોય તો શેર કરો હા છે બે પાન બંને થાળીમાં દઈ બે પાન બસ એક પાન બી બહુ છે તમે લઈ લો આપણા ઘરે આપીએ છીએ થોડું બે ત્રણ પાન ઓકે પંચામૃતની કપ લિક્વિડ વાળી આઈટમ તમારી પાસે 3 છે નાની કપ means copper pot and bigger lota right and panchamrit these 3 things are liquid item so be careful about it शुरू करिए चलो आचमनी पंचपात्र છે તમારા પાસે સ્પૂન આચમની આમાંથી પાણી જમણા હાથમાં લઈ લો and then hold the water ओम पवित्रस्थ वैष्णवजो सवित्रवः प्रसव पुण्याम शरणेन पवित्रेण सूर्य सरस्वती तस्ते पवित्र पते पवित्र पूतस्य कामः पुणे तच्छकेयम ओम अपवित्रः पवित्रो वा श्रवावस्थां गतोपि वाजः स्मरेत पुंडरीकाक्षं स्वबाह्य अभ्यन्तरः शुचिः पुंडरीकाक्षः पुनातमां पुंडरीकाक्षः पुनातमां स्प्रिंकल on your body ओम पुंडरीकाक्षः पुनातु પછી પાણી લઈને 3 દફે જે છે ને આચમની કરી રાખો ઓમ કેશવાય નમઃ સ્વાહા ઓમ second time om madhavaya namah swaha third time om narayanaaya namah swaha fourth time adhoi rakho om rishikeshaya namah swaha hasta prakshalanam tatah bhale tilkam kuryat in your puja thali in the second cup red color kanku is there so help each other and do kanku mataji na keval je છે ને આ ઉપર ओम स्वस्ति न इंद्र वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वैश्रवणेभ्यः
स्वस्ति नो बृहस्पतिर्दधातु प्रकटस्वा मरुतः प्रश्नमातरः शुभं जावानो विदथे कुजकर्मयः अग्निर्जिह्वा मानवः सूरचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु वीर्यसे महि देवहितं जरायुः शतमिन्नु शारदो अन्ति देवा जत्रान् चक्रा जरसन्तनूणां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिखतार्जुगन्तोः अदितिर्द्यौवदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजन अदितिर्जातमदितिर्जनित्वम् द्यौः शान्ति अन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयं नः पशुभ्यः ॐ त्र्यम्बकं यजामहे सुगन्धिं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव बन्धनाद्दितो मुक्षीयमामृतः ॐ जेन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां प्रतिवर्धनामि रक्षेमाचलमाचल ओम भूर्भुवस्व भगवते श्री रक्षाबंधन मुहूर्त देवताभ्यो नमः ओम श्रेष्ठते लक्ष्मीशपत्न्यावहो रात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्यातम् इखन्निखानामुम्म इखान सर्वलोकम् ईशान ओम देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि द्विषो जहि यशो देहि द्विषो जहि बहुत टाइट नहीं करवाना अब मोटी वाली तपेली है ना हमारी चलो नाउ नेक्स्ट इज द चतुर्दश नमस्कार अब हाथ जोड़े नहीं तो देवी देवताओं को नमस्कार कर रखो ओम श्रीमन्महागणपतये नमः ओम लक्ष्मी नारायणाभ्याम नमः ओम उमा महेश्वराभ्याम नमः ओम वाणी हिरण्यगर्भाभ्याम नमः ओम शचि पुरंदराभ्याम नमः ओम माता पितृ चरण कमलेभ्यो नमः ओम इष्ट देवताभ्यो नमः ओम कुल देवताभ्यो नमः ओम ग्राम देवताभ्यो नमः ओम स्थान देवताभ्यो नमः ओम वास्तु देवताभ्यो नमः ओम सर्वेभ्यो देवेभ्यो नमः ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत् कर्म प्रधान भगवती महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः तत्रादौ संकल्पं कुर्यात તમારી બે સંકલ્પ છે ને તો બે સંકલ્પ કરી રાખો જમણા હાથમાં ચોખા થોડો ફૂલ ફૂલની પાંખડી આ પાણી જમણા હાથમાં પકડો અંસાવે તમે નીચેથી હાથ હા ચોખા ફૂલ પાણી आलमबाई ने शांडिल्य आपका हाँ शांडिल्य ना संकृत्य संकृत
ओम चमची કેમ પકડી જમણે રાખો ને આ હાથમાં પકડી રાખો હા ઓકે ओम सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लंबोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि जः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निगमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लांबरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी ओम विष्णवे नमः ओम विष्णवे नमः ओम विष्णवे नमः ओम विष्णुर विष्णुर हरिर हरिः ओम नमः परमात्मने श्री पुराण पुरुषोत्तमस्य श्री विष्णुराज्ञया प्रवर्तमानस्य ब्रह्मणो हरि द्वितीय परार्धे श्री श्वेतवाराह कल्पे क्रौंचक द्वीपे रमणक वर्षे अंतरिक्ष खंडे उत्तरी अमेरिकायाः न्यू जर्सी राज्ये बर्लिन स्थित सनातन हिंदू मंदिर प्रांगण स्थित स्थान विशेषे मासोत्तमे मासे शुभे पुण्य पवित्रतमे मासे आश्विन मासे शुक्ले पक्षे शरद पौर्णिमायां तिथौ वासरः वासरस्तु बुधवासरे शुभ नक्षत्रे शुभ योगे शुभ करणे यथा राशि स्थिते चंद्रे यथा राशि सूर्ये यथा राशि स्थिते देवगुरौ शेषेषु ग्रहेषु यथा यथा राशि स्थान स्थितेषु सत्सु एवं ग्रह गुणकर विशेषण विष्टायाम शुभ पुण्य तिथौ अमुक अमुक तुम्हारा भारद्वाज है ना तुम्हारा काश्यप गोत्रस्य नाम बोली जाओ भारद्वाज गोत्रायाः नाम बोली जाओ सांकृता गोत्रस्य अबीर महोदय स्वपत्निकाः मधुलिना देव्याः स्वपुत्री स्वपुत्र अंशुल कुमारस्य तुम्हारा भी काश्यप गोत्रायाः नाम बोली जाओ दक्षावेन सकल कुटुंबस्य सकल परिवार सहितस्य परिवारनो तुम्हारा ग्रैंड नाम बदानु नाम ले लो सकल कुटुंबस्य सकल परिवार सहितस्य श्रुति स्मृति पुराणोक्त वेदोक्त पुण्य फल प्राप्त्यर्थम अप्राप्त लक्ष्मी प्राप्त्यर्थम प्राप्त लक्ष्मी चिरकाल संरक्षणार्थम सकल मनीप्सित कामना संसिद्ध्यर्थम लोके वारा सभायां तत्वारे वा सर्वत्र यश विजय लाभ आयु कीर्ति प्राप्त्यर्थम व्यापारे व्यवसाये 10 विध लक्ष्मी प्राप्त्यर्थम तथा सेवा क्षेत्रे उत्तरोत्तर क्रमोन्नति पदोन्नति प्राप्त्यर्थम तथा च आदिदैविक आदि भौतिक आध्यात्मिक त्रिवेतापशमरोपणार्थम धर्म अर्थ काम मोक्ष चतुर्विध फल पुरुषार्थ संसिद्ध्यर्थम अद्य दिने कोजागिरी पूर्णिमायाम अंतर्गतेन सायं काले महालक्ष्मी वेलायां भगवान श्री सत्यनारायण देवता प्रत्यर्थम यथा ज्ञानेन मिलितोपचारेण पूजन पूर्वकम तत्कथा श्रवणम चाहम करिष्ये। गणेश ની જે પ્લેટ છે ને આ પ્લેટ ની અંદર મૂકી દો તમારી ગણેશની પ્લેટ આમાં મૂકી तदंगत्वेन प्रथमं गणपति पूजनं कलशाराधनं नवग्रह पूजनं दीप पूजनं दिग्रक्षणं चाहं करिष्ये। ततः संकल्प પછી હાથ જોડીને 10 દિશામાં નમસ્કાર કર્યા ઓમ નમોસ્તુ રુદ્રેભ્યો જય દેવી જય ખાંબરખમેખબઃ તેભ્યો દસ પ્રાચર દસ દક્ષિણા દસ પ્રતિચર दशोदीचर दशोर्ध्वाः तेभ्यो नमो अस्तु तेन बन्तु तेन मृडयन्तु ते जन्तिकमो यशनो द्विष्टितमे खां जम्मे दधमः। ओम दशदिक्पालेभ्यो नमः। हाथ जोड़ने पृथ्वी माता आसन हो नमस्कार करना को ओम पृथ्वी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारि मां देवी पवित्रं कुरु चासनम्। ओम कलशात् ओम कमलासनाय नमः योगासनाय नमः विमलासनाय नमः पद्मासनाय नमः। पशि घंटी नमस्कार करना को ओम आगमनार्थं देवानां गमनार्थं दुरागतां घंटानादं प्रपूजित पश्चात् घंटां प्रपूजयेत। ओम घंटानाद मुहूर्त देवताभ्यो नमः। शंख प्रणाम करना को ओम पांचन्याय विद्महे पवमानाय धीमहि तन्नो शंखः प्रचोदयात्। ओम शंखस्थः पद्मावत्यै नमः। ओम घंटा स्थित गरुडाय नमः। अभी अहिયાં દીવા છે દીવા નમસ્કાર કરી નાખો। ઓમ ભોદીપ બ્રહ્મ રૂપ સ્વમ
कर्म साक्षी यवग्नकृत जावत् पूजा समाप्तिर्स्यात् तावत् त्वं सुस्थिरो भव। ओम कर्म साक्षी नमः। ओम दीप लक्ष्म्यै नमः। હવે હાથમાં થોડો ફૂલની પાકડી ચોખા લઈને ભગવાન ગણપતિનો આવાહન જો દીવા भगवान गणेश नो आवाहन। ओम विघ्नेश्वराय वरदाय सुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय स्तुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो। ओम गणानां त्वा गणपतिगुं हवामहे कवि कवीनां श्रवस्तमं ज्येष्ठराजं ब्रह्मणा दनम। ओम अम्बे अंबिके अम्बालिके नमानयति कशन ससतसुखा सुभद्रिकां काम्पिल्यवासनिम्। ओम सिद्धि बुद्धि शुभलाभ सहिताय श्री गणेश अंबिकाभ्यां नमः। ध्यायामि ध्यान पुष्पं समर्पयामि। गणेश के ऊपर अर्पण कर दो। आवाहयामि आवाहनम समर्पयामि। इदं पुष्पार्थे आसनम आसनार्थे पुष्पम समर्पयामि। પછી કોપર સ્પૂન થી આ ઉપર 4 દફે પાણી અર્પણ કરો ગણપતિ ઉપર। એકદમ થોડું થોડું। ओम एतानि पाद्य ओम नमो गणपताय नमो गणपताय नमः प्रमदपताय नमस्तस्वलंबोदराय गणपताय विघ्नविनाशनाय श्रीसुताय श्रीवर्णमूर्तये नमो नमः। एतानि पाद्यार्घासमयस्तानि पुनरात्मन्यानि। ओम भगवते श्रीमन्महागणपताय नमः। ओम गणेशाभ्यां नमः। ओम सिद्धि बुद्धि शुभलाभ सहिताय श्रीमन्महागणपताय नमः। इदं पादयोः पाद्यं भक्त्योरर्घ्यं मध्यं मुखे आचमनीयमाचमनीयम्। सर्वांगे स्नानं जलं समर्पयामि। Then carefully use the panchamrit. 5 drop panchamrita offered to Lord Ganpati. है ना, ये हमारा स्पून हुआ है ना चमची। ओम पंचनद्यः सरस्वतीमपि जन। अच्छे ग्लास ने अंदर छे चमची। हाँ हाँ बरोबर। ओम पंचामृतं मया नीतं पयोदधे घृतं मधु शर्करया च समायुक्तं स्नानार्थं प्रतिगृह्यताम्। इदम पंचामृत स्नानीयम। ओम भगवते श्री सिद्धि बुद्धि शुभलाभ सहिताय श्रीमन् महागणपतये नमः। गणेश अंबिकाभ्यां नमः। पंचामृत स्नानीयम समर्पयामि। હવે ધીમે ધીમે પાણીથી જે છે ને થોડો ગણપતિ ઉપર છાંટતા રહો। ओम नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम्। ऑनलाइन भी हूँ और सत्यानारायण कथा चल रही है। ओके। ओम प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम्। आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिण्डाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाक्रमं नवम भालचंद्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु द्वादशैतानि नामानि त्रिसन्ध्यं च पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां पुत्रार्थी लभते पुत्रान् जपेत गणपति स्तोत्रं खड्भिर्मासै संवत्सरेण सिद्धिं च लभते नात्र अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वाजः समर्पयेत तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशं गणपति स्तोत्रं संपूर्णम्। ओम इदं अमृतोदक अभिषेकम अर्पणमस्तु। अब क्लीन वाटर थी भगवान गणपति नो क्लीन करो और जे पानी जे छे ने તમારી પાસે એમ્પ્ટી તપેલી હોય આ તપેલી એક અહીંયા और ચાલો જેના પાસ પડે આમાં દક્ષાબેન પાસે છે ને ખાલી વાલી તપેલી એ દક્ષાબેન પાસે આપો। हाँ खाली हाँ हाँ पानी आना जावा दो। प्लेट क्लीन करी राखो। प्लेट भी क्लीन करी राखो पानी। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी स्नानार्थं प्रतिगृह्यताम्। ओम भूर्भुवस्वः भगवते श्री सिद्धि बुद्धि शुभलाभ सहिताय श्रीमन्महागणपतये नमः। गणेशाभ्यां नमः। इदं शुद्धोदक स्नानीयं समर्पयामि।
पयामि शुद्धोदक स्नानं समर्पयामि शुद्धोदक स्नानान्ते शुद्धाचमनीं समर्पयामि बस अभी आप प्लेट क्लीन करिए एक ફૂલની પાંખડી પ્લેટની અંદર વ્હાઈટ પ્લેટની અંદર એક જ ફૂલની પાંખડી ફૂલની પાંખડી આ ઉપર ગણેશ આ ઉપર ગણેશ ગણપતિનો મૂર્તિ હવે જો તમારી પૂજા થાળીની અંદર જે છે ને 4 નારા છડી હોય એક નારા છડી લેવી મેક ધ લૂપ ओम सर्वभूषादिके सौम्ये लोकलज्जा निवारणे मयोपपादिते तुभ्यं वाससे प्रतिगृहताम् ओम भूर्भुवस्व भगवते श्री सिद्धि बुद्धि सुबलाभसहिताय श्रीमन्महागणपतये नमः इदं वस्त्रोपवस्त्रं समर्पयामि ओम भूर्भुवस्व भगवते श्री सिद्धि बुद्धि सुबलाभसहिताय श्रीमन्महागणपतये नमः હવે ગણપતિનો ચાંગલા કરો કંકુ સિંદૂર હલ્દી ओम कुंकुमं कामनादिव्यं कामने कामदं शुभं कुंकुमेनार्चितो देव अतः शांतिं प्रयच्छ मे ओम सिंदूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुभदं कामदं चैव सिंदूरं प्रति गृह्णामि चोखा ओम अक्षताश्च सुरश्रेष्ठ कुंकुमाग्रा शोभिता मया निवेदितो भक्त्या बाकी त्या मुख्य 6th कपनी अंदर बरोबर चोखा अर्पण કરી દીધું પછી ફૂલ ओम माल्यादीनि सुगंधीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पानि पूजार्थं प्रतिगृह्यताम् હવે અબીર ગુલાલ બાકી છે ને તો અબીર ગુલાલ અર્પણ ओम श्वेत चूर्णम रक्त चूर्णम हरिद्रां कुंकुमं तथा सिंदूरेणार्चितो देव अतः शांति प्रयच्छ मे एतानि नाना परिमल सौभाग्य द्रव्यानि समर्पयामि પછી હાથની અંદર એક फ्रूट ओम इदं धूपार्थे आपः समर्पयामि इदं दीपार्थे आपः समर्पयामि ओम धूप दीपान्ते शुद्धाचमनीं जलं समर्पयामि પછી નૈવેદ્ય હાથની અંદર फ्रूट पकड़ी राखो आ ऊपर पानी छाटो ओम ब्रह्मार्पणम ब्रह्मभिः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गम्यव्यं ब्रह्म कर्म समाधिना ओम भगवते श्री सिद्धि बुद्धि सुबलाभसहिताय श्री गणेशाभ्याम नमः नैवेद्यम समर्पयामि તમારા પાસે ગણેશની માટે જે છે ને વ્હાઈટ પ્લેટ હતી બે પ્લેટ વ્હાઈટ કલર રાઈટ એમાં ગણેશ રાઈટ चलो अभी गणेश ने जमा શું કરો જમાઈ દો પછી यदि महाराज भूली जाए तो चल ओम प्राणाय स्वाहा ओम अपानाय ओम व्यानाय ओम उदानाय ओम समानाय स्वाहा पादपे पानी ओम मध्य मध्य पानी ओम जलम समर्पयामि गणेश ની અંદર તમારી પાસે કોપરની પ્લેટ છે ને આની અંદર મૂકો હા मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि हस्तप्रक्षालनं समर्पयामि मुखप्रक्षालनं समर्पयामि करोद्वर्णार्थे गन्धं समर्पयामि अवे थोड़ो चोखा ओम हिरण्यगर्भः समवर्तताग्रे भूतसजातः पत्रेकासि सौदाधारपति द्यामते मां कस्मै देवाय हविखा विधेम इदं द्रवदक्षिणां समर्पयामि द्रवदक्षिणा पछि प्रदक्षिणा ओम जानि कानि च पापानि जन्मान्तराकृतानि च तानि सर्वाणि नश्यन्तु तदभिक्षणा पदे पदे फूल चोखा हाथ में ले लो ओम गजाननं भूतगणादिसेवितं कपिध्वजम्बूकफलचारुभक्षणम् उमासुतं शोकविनाशकारकम् नमामि विघ्नेश्वर पाद पंकजम् ओम नमो देव्यै महादेव्यै शिवाय
भद्रायै नियताः प्रणताः स्मताम्। ओम भगवते श्री सिद्धि बुद्धि सोलाभ समेत श्री गणेश अंबिकाभ्याम नमः। इदं प्रार्थना पूर्वक नमस्कारान् समर्पयामि। एक आचमने जल ताम्री अंदर ओम अनेन कृतेन पूजनेन भगवान श्री महागणपति देवता प्रीताम नमः। હવે ગણેશના મૂર્તિ જે છે ને લઈને કઈ બાજુમાં કરી દો તમે. બાજુમાં લઈ Be careful, sir. Adrián. પેલા થેલીમાં પેલા. આગળ જગ્યા ખાલી. બરોબર. હવે next is the कलश पूजा. तो कलसा जी अगर मान लो be careful water is inside. कलसा जी ની અંદર નાગરવેલના પાન બી હોય છે ને, શ્રીફળ છે ને પાસે પૂજા કરીને પાસે. ઓકે ચાલો હવે જમણા હાથે કલસાજીમાં હાથ રાખો. ओम कलशस्य मुखे विष्णु कंठे रुद्र समार्तः मूले त्वस्य ब्रह्म मध्ये मार्गणा स्मृताः कुक्षौ दोसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदो अथ यजुर्वेदः सामवेदो ह्यधर्मणः अंगैश्च सहिताः सर्वे कलशस्य तु समास्ताः अत्र गायत्री सावित्री शांति पुष्टि करी तथा आयान्तु देव पूजार्थं दुरित क्षयकारकाः. चार दफे पानी कलशनी अंदर. ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले अस्मिन् सन्निधिं कुरु. अब ये फूलनी पाखड़ी ले लो, थोड़ो हरदर चोखा लेने कलशानी अंदर मूकी. सकलोपचारार्थे गंधाक्षर पुष्पानि समर्पयामि. नागरवेल पान ने हाथ लगा. ओम अम्बे अंबिके अम्बालिके नमानयति कश्चन ससत सुखा सुभद्रिकां काम्पिल्यवासनीम् इदं पंचपल्लवान स्वरूपेण ताम्बूलपत्राणि समर्पयामि. अब श्रीफल कोकोनट आज कोकोनट ની આઈ છે ને ઉપરમાં કેવલ એક પાન જોઈએ, એક પાન. that's it. હવે કોકોનટ નારિયેળ. હા બરોબર. ओम श्रेष्ठते लक्ष्मी शब्दन्यावहोरात्रे पार्श्वे नक्षत्राणि रूपम स्नोव्यातम इखन लिखानाम मैखान सर्वलोकम इखान. आजो आ कन्वर्सेशन कोरी ना जाए. हां बरोबर ने. चल હવે થોડો ચોખા લઈને શ્રીફળ ઉપર મૂકો. ઓમ मनोजूतर्जुकतामाजिष्य बृहस्पतिर्जगमिमन्तनोत्वरष्टम जगगुंशं दाद विश्वे देवास हेमादयन्तां प्रतिष्ठ. ओम वर्णारत्य भय देवताभ्यो नमः. आवाहयामि स्थापयामि पूजयामि. अवित्रंत पे थोड़ा थोड़ा पानी श्रीफल ऊपर छाटो. ओम एतानि मात्यार्घाचमनि अष्टानि वर्णाचमनियानि. ओम भगवते श्री वरुणाराध्यावाहित देवताभ्यो नमः. इदं पादयोः पाद्यं समर्पयामि. हस्तयोः अर्घ्यं समर्पयामि. मुखे आचमनीं समर्पयामि. अब जो बीजी नारा छड़ी थाली माल ले लो છે ને, એ નારિયેળ ઉપર જે છે ને બાંધી દો. ओम बसोः पवित्रमसि सतधारं बसोः पवित्रमसि सहस्रधारं देव सदा सविता पुनाद बसोः पवित्रेण सतधारेण सुप्वा काम दुःखः इदं वस्त्रोपवस्त्रं समर्पयामि. सर्वभूषादिकेशं ये लोकलज्जा निवारणे मयोपपादिते तुभ्यं वाससि प्रतिगृह्यताम्. नारियल माने तो कलशनी कंठनी अंदर ज्યાં भी હોય ત્યાં બાંધો. चलो હવે ચારો બાજુ કલશની ચારો બાજુ ચારો ચાંગલા. ફિફ્થ વન ઓન ધ ચાંગલા કંકુથી કરો. તો આની બાટકી ક્યાં ગઈ? કંકુથી. ओम पूर्वे ऋग्वेदाय नमः. ऋग्वेदं संपूजयामि. दक्षिणे यजुर्वेदाय नमः. यजुर्वेदं संपूजयामि. पश्चिमे सामवेदाय नमः. सामवेदं संपूजयामि. उत्तरे अथर्ववेदाय नमः. अथर्ववेदं संपूजयामि. These are four, है ना? And fifth one coconut. ओम मध्ये अपां पतये वरुणाय नमः. केयरफुल या कलश पड़ी ना जाए. मध्ये अपां पतये वरुणाय नमः. अबे हाथ में फूल चोखा पकड़ी रखो, है ना? ओम नमो नमस्ते स्फटिक प्रभाय सुसु
सुमंगलाय शुभासहस्ताय झकासनाय जलादिनाथाय नमो नमस्ते पाशपानि नमस्तोभ्यं पद्मनी जीवनायक यावत् पूजां करिष्यामि तावत् त्वं सुस्थिरो भव। ओम भगवते श्री कलशाधिष्ठित वरुणाराध्य देवताभ्यो नमः। सकलोपचारार्थे गंधाक्षत पुष्पाणि समर्पयामि। बन्ने हाथी कलश उठाओ माथे लगाओ। ओम तदेव लगनं सुदिदं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन्द्रयुगम् स्मरामि। હવે ગણેશની પાછળમાં મૂકી દો કલશ. ઓમ લાભસ્તેષાં જયસ્તેષાં કઈ બાજુમાં તો તમારે આગળમાં જે છે ને જગ્યા બની જાય. લાભસ્તેષાં જયસ્તેષાં કૃતસ્તેષાં પરાજય જયેષામિન્દીવરશ્યામો હૃદયસ્થો જનાર્દનः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविष्णुरुद्र ध्रुवादिरमतिरमम अनन्याश्चिन्तयन्तो मां ये च जनाः परिभाषते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। अनेन कृतेन पूजनेन भगवान श्री कलशाधिष्ठित वरुणादित्य देवता प्रियतां नमः। अब नेक्स्ट पूजा જે છે નવગ્રહની પૂજા છે। નવગ્રહ માટે તમારા પાસે એક જ વ્હાઇટ પ્લેટ હોય ફોમની, આની અંદર એક સોપારી હોય જો છે। વ્હાઇટ પ્લેટ તમારી ક્યાં ગઈ? એમને કલશ એની ઉપર આપું છે વ્હાઇટ પ્લેટ ની અંદર એક ફૂલની પાંખડી મૂકો અને તો અહીંયાથી લઈ આના છે ભલે હા ફૂલની પાંખડી આ ઉપર સોપારી મૂકો બરોબર। ચાલો હવે હાથમાં ફૂલ ચોખા લઈને નવગ્રહનું ध्यान બહુ કોમન શ્લોક છે। ओम ब्रह्मा मुरारे त्रिपुरांतकारी भानु शशि भूमि सुतो बुधश्च गुरुश्च शुक्र शनिराहु केतवः सर्वे ग्रहा शान्तिकरा भवन्तु। ओम आदित्यादि नवग्रहादि देवताभ्यो नमः। ध्यायामि आवाहयामि स्थापयामि पूजयामि। सुपारी ऊपर मूको। હવે પાણી ચમચીથી જે છે ને આ ઉપર 4 વખત પાણી મૂકો થોડું। ઓમ એતાनि પાદ્યાર્ઘાચમણે સ્નાની વૃણાચમણ્યાनि ઓમ ભર્વસ્વ ભગવતે શ્રી સૂર્યાદિ નવગ્રહાદि દેવતાભ્યો નમઃ। ઇદં પાદયોઃ પાદ્યં સમર હસ્તયોરર્ઘ્યં અર્ઘ્યં मुखे आचमनीमाचमनीयं सर्वांगे स्वस्नानियं जलं समर्पयामि। पंचामृत ओम पयोदधिकृतं चैव मधु च शर्करान्वितं पंचामृतं मया नीतं स्नानार्थं प्रति गृहतां। ओम भूर्भुवस्व भगवते श्री सूर्यादि नवग्रहादि देवताभ्यो नमः। पंचामृत स्नानियं समर्पयामि। पंचामृत स्नानियम समर्पयामि। પછી પાણી લઈને એ પાણી છે ને દક્ષાવંતર કપની અંદર ના હોય તો જગમાં છે પાણી। હવે ધીમે ધીમે નવગ્રહ ઉપર પાણી અર્પણ કરો। ओम जपा कुसुम संकाशं काशपेयं महादुतिं तमोरिं सरपापगनं प्रणतोऽस्मि दिवाकरं दधिशङ्ख तुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिमं सम्भोरमुकुट भूषणं धरणीगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं सत्यस्तं च मङ्गलं प्रणमाम्यहं प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं अद्भुतं प्रणमाम्यहं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दोर्णकालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं हिम नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्ड सम्भूतं तं नमामि शनैश्चरं अर्धकायं महावीर्यं चन्द्रादित्य विवर्धनं सिंहकाग्रवसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहं ओम भूर्भुवस्व भगवते श्री आदित्यादि नवग्रहादि देवताभ्यो नमः।
અમૃતોદક અભિષેકમ અર્પણમસ્તુ. હવે ગણેશની તરીકે ક્લીન વોટરથી ક્લીન કરો. એ જે પાણી છે એ બોલમાં, એક બોલ છે ને આમાં મૂકો. ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी स्नानार्थं प्रतिगृह्यताम्. ओम भर्गस्व भगवते श्री सूर्यादि नवग्रहादि देवताभ्यो नमः. शुद्धोदक स्नानियं समर भयामी. शुद्धोदक स्नानांते शुद्ध आचमनियं समर. आ प्लेट जे છે ને પ્લેટ ની પાણી તપેલીમાં મૂકો, કરી રાખો. પાણી છે ને, પાણી મંજુબેન એના આ જગ લઈ લો. પાણી ઘણું છે. હવે પ્લેટની અંદર એક જ ફૂલની પાંખડી મૂકો. ફૂલની પાંખડીની ઉપર આ નવગ્રહ વાલી સોપારી મૂકો. બરોબર. હવે પૂજાની થાળીની અંદર એક જ બીજી નારાછડી હોય. મેઘદલુ. ओम जुवासुवासाः परिवीतागासंश्रयान् भवति जायमानः तं धीरासा कवयो उन्नयन्ति स्वाध्यो मनसा देवयन्तः. इदं वस्त्रोपवस्त्रं समर्पयामि. वस्त्रोपवस्त्रान्ते कंकु चोखा. ओम कुंकुमं कामना दिव्यं कामदं कामसंभवं कुंकुमेनार्चितो देव अतः शान्तिं प्रयच्छ मे. कंकु चोखा. પછી ફૂલ. ओम अक्षताश्च सुरश्रेष्ठ कुंकुमाक्ताश शोभिता मया निवेदितो भक्त्या प्रियाः परमेश्वर. माल्यादीनि सुगंधीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम्. પછી अबीर गुलाल हरदर सिंदूर. ओम श्वेत चूर्णम रक्त चूर्णम हरिद्राम कुंकुमम तथा सिंदूरेणार्चितो देव अतः शांतिं प्रयच्छ मे. एतानि नाना परिमल सौभाग्य द्रव्याणि समर्पयामि. धूपम आग्रापयामि दीपकम समदर्शयामि. एक बीजी फ्रूट लई लो. તમારી પાસે 3 ફ્રૂટ છે ને, હાથમાં લઈને આ ઉપર પાણી છાંટો. ओम नाभ्या आसीदंतरिक्षगुं शीर्ष्णो द्यौहौ समवर्तत पद्भ्यां भूमिर्दिलश्रोतात् तथा लोकान् अकल्पयन्. ओम भगवते श्री आदित्यादि नवग्रहादि देवताभ्यो नमः. इदं नैवेद्यं समर्पयामि. ओम प्राणाय स्वाहा. ओम अपानाय स्वाहा. ओम ज्ञानाय स्वाहा. ओम उदानाय स्वाहा. ओम समानाय स्वाहा. 5 दफे पानी તમારી જે નાની વાલી કોપર પ્લેટ છે ને આની અંદર. ઓમ મધ્યે મધ્યે પાનીયમ જલમ સમર્પયામિ. ઉત્તરાપોષણમ સમર્પયામિ. હસ્ત પ્રક્ષાલનમ સમર્પયામિ. મુખ પ્રક્ષાલનમ સમર્પયામિ. કરોદ્વરણાર્થે ગંધમ સમર્પયામિ. હવે હાથમાં ફૂલ ચોખા લઈ. ओम सूर्यः सौर्यमथेन्दुरोच्च पदवीं सनमंगलं मंगलः सदबोधिं च बुधो गुरुश्च गुरुतां. शुक्रं सुखं शंशनिः राहुर्बाहुबलं करोतु सततं. केतुं कुलस्योन्नतिं नित्यं प्रीतिकरा भवन्तु मम ते सर्वे अनुकूला ग्रहाः. ओम आदित्याय च सोमाय मंगलाय बुधाय च गुरु शुक्र शनिभ्यश्च राहवे केतवे नमः. ओम भगवते श्री आदित्यादि नवग्रहादि देवताभ्यो नमः. इदं प्रार्थना पूर्वकं नमस्कारान् समर्पयामि. सकलोपचारार्थे गन्धाक्षत पुष्पाणि समर्पयामि. अनेन कृतेन पूजनेन भगवान श्री आदित्यादि नवग्रहाः प्रियन्तां नमः नमः. હવે નવગ્રહની પ્લેટ લઈને ગણેશની या કલશની આજુબાજુ મૂકી દો. આગળમાં જગ્યા આ પ્લેટ ચાપી દો. આ પાણી જગમાં પાણી ના ના મને ના જોઈએ ત્યાં રાખો તો ખબર ના પડે ને કોણ કોના છે. ચાલો હવે જો તમારા પાસે છે ને અગર मोटी वाली कॉपर प्लेट हो राइट, ये सामने रखो. मोटी वाली कॉपर प्लेट आनी अंदर भगवान की मूर्ति नहीं, ये तो छे, ये आनी अंदर छे राइट.
પાછળ એક એપલ મૂકી દો ને તો તો સપોર્ટ મળશે એક એપલ નીકળે. ના ના એક એપલ ના કારણ કે ઘણી વખત અણવા જો તમે ચાલુ કરશો ને હા બસ હા બરોબર હવે શરૂ કરીએ દક્ષાબેન ફૂલ છે તમારી પાસે ચલો હાથમાં હવે ફૂલ લો ચોખા લો આજે કોજાગરી પૂર્ણિમા છે તો પહેલા મહાલક્ષ્મીનું ધ્યાન ફર્સ્ટ ગોડેસ મહાલક્ષ્મી ओम सरसज निलये सरोज हस्ते धवल करां शुकगंधमाल्य शोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवन भूतिकरी प्रसीद मह्यम ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः महालक्ष्मीं ध्यायामि ध्यान पुष्पम समर्पयामि भगवान के चरण के अंदर ध्यायामि ध्यान पुष्पम समर्पयामि अबे हाँ यम आकाशवाणी चलो फूल अगेन टेक द फ्लावर एंड चोखा अबे भगवान सत्यनारायण नो ध्यान ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ओम भगवती महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः ध्यायामि ध्यान पुष्पम समर्पयामि थोड़ो चोखा लईने थोड़ो वेरी लिटिल ओम मनोजूर्जुगतामाज्यस्य बृहस्पतिर्जगमिमन्तनोत्वरिष्टं जगिकुं समिमं दधातु विश्वे देवास इदमादयन्ताम् ओम प्रतिष्ठा ओम महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः आवाहयामि आवाहनं समर्पयामि एक ज फूल लईने आसन प्रमाणे एना आसन मुको ओम पुरुष एवेदकुं सर्वं जदभूतं यच्च भव्यं उतामृतत्वसुयेसानो जदन्ने नातिरोहति ओम भगवती महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः इदं पुष्प आसनं समर्पयामि एक चमची पानी just hold it in the hand and after the mantra this water goes on his feet ओम एतावानस्य महिमातो ज्यायांश पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे ओम भगवती महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः इदं पादयोः पाद्यं समर्पयामि again take the water this time mix little bit chokha one flower petal little bit turmeric powder it is called arghya and after the mantra offer in his hands ओम त्रिपादोर्ध्वउदय पुरुष पादो सेहा भवत् पुनः ततो विक्रामत शासनानशने अभि ओम भगवते श्री सत्यदेवाय नमः इदं हस्तियोरर्घ्यं अर्घ्यं समर्पयामि again take water this time offer in his mouth ओम ततो विराजजायत विराजो अधिपूरुषः सजातो अत्यर्चत पश्चात् भूमिमथो पुरः ओम भगवते श्री सत्यदेवाय नमः इदं मुखे आचमनीमाचमनीयं समर्पयामि again take water this time offer on his head ओम गंगे च जमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी स्नानार्थं प्रतिगृह्यताम् ओम भगवते श्री सत्यदेवाय नमः इदं शुद्धोदक स्नानियं समर्पयामि now use the panchamrit this time generously ग्लास पकड़े रखो पास दफे ओम ग्लास थी करो ना भगवान पंचामृत चमची थी ना ओम पंचनद्यः सरस्वतीमपि जन्ते सस्रोतसः सरस्वती तो पंचधासो देशे अभवत् सरिता पयोदधे घृतं चैव मधु च शर्करान्वितं पंचामृतं मया नीतम् अस्नानार्थं प्रति गृह्यताम् इदं बस पंचामृत स्नानियं समर्पयामि पंचामृत स्नानान्ते अगेन 1 spoon water पंचामृत स्नानान्ते शुद्धोदक स्नानियं समर्पयामि शुद्धोदक स्नानान्ते शुद्धाचमनीयं समर्पयामि नाउ कंकु चोखा ओम पंचोपचारैः संपूज्य कंकु चोखा फूल
पंचोपचारैः संपूज्य હવે આ વખત જે છે ને પાણી ભરી because now I am going to recite the Purusha Sukta. છે ને પાણી લઈ લો ચાલો શરૂ કરીએ હવે ધીમે ધીમે પાણી છે ને ભગવાન ઉપર ચાલે बोल श्री सत्यदेव आराम थी हाँ क्या कि प्लेट भरी ना जाए नहीं तो इफ पॉसिबल यूज द चमची ओम सहस्रशीरखः पुरुषः सहस्राक्षः सहस्रपात् स भूमिकुं सर्वतस्पृद्वात्यातिशदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वशेषाणो जदग्ने नातिरोहति एतावास्य महिमातो जयाशपुरुषः आदोस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्वपुरैपुरुषः पादोसेह पवपुरः ततो विश्वं जगामः शासनादशने अभि तस्मात् विराजो अधिपुरुषः सजातो अत्यर्चत पश्चाद्योतिमतो पुरः तस्मात् जग्या सर्वभूतः देवायज्ञपदम्बद वसन्तो अस्यासीधाज्यम् भीष्महितवर्षरद्गविः सप्तास्यासन्परिणया त्रिसप्तसमिदकृताः देवा यद्यज्ञं तद्वानाः अवदन् पुरुषं पशुं तं यज्ञं वरुदिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिषयक्षये तस्मात् यज्ञात् सर्वौषः समृतं पृषदाज्यं पशुस्ताचक्रे वायुव्यानारण्याग्राम्या च तस्मात् सर्वभूतः च सामानि जग्गिरे नन्दापुं जग्गिरे तस्मात् अजायत तस्मादक्ष्व अजायन्त ये केचो भयावतः गावो न जग्निः तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहु कावूरुपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराज्यन्यकृतः ऊरु तदस्य हिद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रस्नाग्निभ्य प्राणाद् वायुरजायत नाभ्या आसीत् अन्तरिक्षं शीष्णोढ्यो समवर्तत पद्भ्यामोमरजसरोहात् तथा लोकाम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तपतस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते नाका पुरस्ताद् विमुदा जहार शक्रप्रविद्वान् त्रिशस्यतस्रः तमेवं विद्वान् अमृतैक भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तान् धर्मान् प्रथमान्यासन् तेनाकं महिमानः साव्या सन्ति देवाः अद्वय संभूत पृथिव्यैरसाच विश्वकर्मणः समवर्तताग्रे तस्य दृष्टा विततद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् मादित्यवर्णं तमसत्त्वरस्तात् तमेवं विद्वान् अमृतैक भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधायते तस्य धीरा परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेतसः यो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय कामाय ऋचं रामं जनयन्तः देव अग्रे ततब्रुवन् यस्यैवं ब्राह्मणो विद्यातस्य देवासंवशे वीक्षते लक्ष्मी च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनोयाक्तम् इष्टं मनीषान सर्वं मनीषान सर्वलोकं महीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु पेशसं सन्नो अस्तु द्विपदे चं चतुष्पदे ओम शांति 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 नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी
प्रचोदयात् इदम् अमृतोदकाभिषेकम् अर्पणमस्तु इदं कृष्ण यजुर्वेदीय पुरुष सूक्तेन द्वारा अभिषेकम अर्पणमस्तु. चलो હવે ભગવાનની થાળીની અંદરથી એક એક ફૂલની પાંખડી લે. Just smell it, touch it on your forehead, make one circle around your head. પછી બીજી પ્લેટની અંદર હાથ ધોયા. ભગવાનને સ્નાન કરાવો, ભગવાનને ક્લીન કરો, પ્લેટ ને જે બી પાણી છે એ તપેલીમાં મૂકો. ગંગા સિંધુ સરસ્વતી ચ જમુના ગોદાવરી નર્મદા કાવેરી સરયુ મહેન્દ્ર તનય ચરમન્વતી વેગિકા क्षिप्रा विप्रवती महासुरनदी ख्याता गया गंडकी पूर्ण जलेन समुद्र सहिता स्नानं सदा मंगलम् स्नानं सदा मंगलम् जमुना जलमा केसर धोई स्नान कराऊं श्यामला लाड लड़ाऊं मलांगे लोचे आपो वस्त्रो प्रीतो पीतांबर रमा तेल सुगंधी नाकी हुआ कड़िया तुझे जमुना जलमा केसर धोई स्नान कराऊं मला कुम कुम केरो तिलक लगाओ विक्रम तारा बाल अलबेली आंखों भुवंजन मारा हंसते जाऊं बाटे छाटे नाचे उठूं मां नजर न लागे श्याम सुंदर ने टपका पगमा झांझर रुम झुम बाजे करमा बालमा कंठे माला काने कुंडल चोरे चितरू चालमा मोर मुकुट माथे पहराऊं आपो मुरली तमा कृष्ण कृपालु निरखी शोभा बालमा दूध कटोरी भरी ने आपू पियो ने मारा मला भक्त मुडल ने निरखी शोभा को चरणे मला जमुना जलमा केसर धोई स्नान कराओ मला. बोल श्री कृष्ण कन्हैया लाल की जय. श्री सत्यदेव भगवान की जय. अभी नारा छड़ी ये છે તમારી થાળીની અંદર એ લઈ લો. મેં કલ્લુ ओम सर्वभूषादिके सौम्ये लोकलज्जा निवारणे मयोपपादिते तोभ्यं वाससे प्रति गृहताम्. ओम भूर्भुवस्व भगवते श्री सत्यदेवाय नमः. इदम वस्त्रोपवस्त्रं समर्पयामि. એ ત્રીજી છે. હવે ચોથી નારા છડી તમારી થાળીની અંદર ના હોય તો આ ओम नवभिरतन्तुभिरयुक्तं त्रिगुणं देवतामयम् उपवीतं प्रयच्छामि गृहाण परमेश्वर. नवभिरतन्तुभिरयुक्तं त्रिगुणं देवतामयम् उपवीतं प्रयच्छामि गृहाण परमेश्वर. ओम भूर्भुवस्व भगवते श्री सत्यदेवाय नमः. इदं यज्ञोपवीतं समर्पयामि. कंकुली चांगला चोखा
ओम कुंकुमं कामना दिव्यं कामदं कामसंभवं कुंकुमेनार्चितो देव अतः शान्तिं प्रयच्छ मे। ओम इदं कुंकुमाभरणं भगवते श्री सत्यदेवाय नमः। कुंकुमाभरणं समर्पयामि। ओम अक्षताश्च सुरश्रेष्ठ कुंकुमाक्ता सुशोभिता मया निवेदितो भक्त्या गृहाण परमेश्वर इदमक्षतं समर्पयामि। હું આપી દઉં એમાંથી આપી દઉં આમાંથી આપો આ પ્લેટમાં લઈ લો मंजू बेन आप मंजू बेन आप ओ मंजू बेन हाले लो चल ओम मल्यादीनि सुगंधिनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रति गृह्यताम। रमेश भाई नमः बोले ने तो एक फूलनी पाकड़ी કેટલા एक फूलनी पाकड़ी તમે તમારા ભગવાનની ઉપર તમે તમારા ભગવાન ओके। ओम सत्याय नमः ओम सत्याय नमः ओम सत्यभूताय नमः ओम सत्यपुरुषाय नमः ओम सत्यनाथाय नमः ओम सत्यसाक्षिणे नमः ओम सत्ययोगाय नमः ओम सत्यज्ञानाय नमः ओम सत्यज्ञानप्रियाय नमः ओम सत्यनिधये नमः ओम सत्यसंभवाय नमः ओम सत्यप्रभवे नमः ओम सत्येश्वराय नमः ओम सत्यकामिने नमः ओम सत्यपवित्राय नमः ओम सत्यमंगलाय नमः ओम सत्यकल्पाय नमः ओम सत्यप्रजापतये नमः ओम सत्यविक्रमाय नमः ओम सत्यसिद्धाय नमः ओम सत्याच्युताय नमः ओम सत्यवीराय नमः ओम सत्यबोधाय नमः ओम सत्यधर्माय नमः ओम सत्याग्रजाय नमः ओम सत्यसंतुष्टाय नमः ओम सत्यवराहाय नमः ओम सत्यपरायणाय नमः ओम सत्यपूर्णाय नमः ओम सत्योषधाय नमः ओम सत्य शाश्वताय नमः ओम सत्य प्रवर्तनाय नमः ओम सत्य विभवे नमः ओम सत्य ज्येष्ठाय नमः ओम सत्य श्रेष्ठाय नमः ओम सत्य विक्रमिणे नमः ओम सत्य दत्तिने नमः ओम सत्य मेधाय नमः ओम सत्य धीराय नमः ओम सत्य कृतये नमः ओम सत्य कलाय नमः ओम सत्य वत्सलाय नमः ओम सत्य वसवे नमः ओम सत्य मोघाय नमः ओम सत्य रुद्राय नमः ओम सत्य ब्रह्मणे नमः ओम सत्यामृताय नमः ओम सत्य वेदांगाय नमः ओम सत्य चतुरात्मने नमः ओम सत्य भोक्त्रे नमः ओम सत्य शुचये नमः ओम सत्याचिदाय नमः ओम सत्येन्द्रियाय नमः ओम सत्य संगाय नमः ओम सत्य स्वर्गाय नमः ओम सत्य नियमाय नमः ओम सत्य वेदाय नमः ओम सत्य वेद्याय नमः ओम सत्य पीयूषाय नमः ओम सत्यमयाय नमः ओम सत्य मोहाय नमः ओम सत्य सुंदराय नमः ओम सत्य सागराय नमः ओम सत्य तपसे नमः ओम सत्य सिंहाय नमः ओम सत्य मृगाय नमः ओम सत्य लोकपालकाय नमः ओम सत्य स्थिराय नमः ओम सत्य रक्षकाय नमः ओम सत्य दिक्पालकाय नमः ओम सत्य धनुर्धराय नमः ओम सत्य भुजाय नमः ओम सत्य वाक्याय नमः ओम सत्य गुरुवे नमः ओम सत्य न्यायाय नमः ओम सत्य साक्षिणे नमः ओम सत्य समृद्धाय नमः ओम सत्य संप्रदायाय नमः ओम सत्य वग्नवे नमः ओम सत्य वायुवे नमः ओम सत्य शिक्षकाय नमः ओम सत्यानंदाय नमः ओम सत्य ओम सत्य नीरजाय नमः ओम सत्य श्रीपदाय नमः ओम सत्य गुप्ताय नमः ओम सत्योदराय नमः ओम सत्य हृदयाय नमः
ओम सत्यकमलाय नमः ओम सत्यनालाय नमः ओम सत्यहस्ताय नमः ओम सत्यभागवे नमः ओम सत्यजिह्वाय नमः ओम सत्यमुख्याय नमः ओम सत्यदंष्ट्राय नमः ओम सत्यनासिकाय नमः ओम सत्यश्रोत्रे नमः ओम सत्यचक्षुषे नमः ओम सत्यशिरसे नमः ओम सत्यमुकुटाय नमः ओम सत्याम्बराय नमः ओम सत्याभरणाय नमः ओम सत्यायुधा ओम सत्यायुधाय नमः ओम सत्यायुधाय नमः ओम सत्यश्रीवल्लभाय नमः ओम सत्यगुप्ताय नमः ओम सत्यधृताय नमः ओम सत्यभामावतारकाय नमः ओम सत्यगृहरूपिणे नमः ओम सत्यनारायण स्वामिने नमः नानाविध पुष्पाणि समर्पयामि नानाविध परिमल पत्र पुष्पाक्षरांच समर्पयामि अबीर गुलाल हल्दी છે પાવડર એ ચડાવો ओम अबीरं च गुलालं च चोवा चन्दनमेव च अबीरेणार्चितो देव अतः शान्तिं प्रयच्छ मे ओम भूर्भुवस्सुः भगवते श्री सत्यदेवाय नमः नाना परिमल सौभाग्य चूर्णं अबीर गुलाल नाना परिमल सौभाग्य द्रव्यम समर्पयामि પછી તુલસાજીની પાન હતી એ બી ચડાવો ओम तुलसीं हेम रूपां च रत्न रूपां च मंजरीं भव मोक्ष प्रजानित्यं अर्पयामि हरिप्रिया थोड़ो टाइम दो अर्पयामि हरिप्रिया ओम इदं तुलसी पत्रं भगवते श्री सत्यदेवाय नमः तुलसी दलं समर्पयामि બે ચમચી પાણી તપેલી જે તમારી તાંબડી છે આની અંદર ओम ब्राह्मणोस्य मुखमासीत् बाहु राजन्यः कृतः पूरो तदस्य विनवश्यः पद्यागं सूत्रो अजायत धूपम् आघ्रापयामि ओम साज्यं च वरति संयुक्तं दहनिरायोजितं मया दीपकं गृहाणमे देव त्रैलोक्यमतिनिरापहं दीपकं संदर्शयामि धूपम् आघ्रापयामि दीपकं संदर्शयामि नैवेद्यं निवेदयामि હવે નાગરવેલના પાન છે તમારી થાળીની અંદર નાગરવેલના પાન લઈ લો है ना केरा છે તો केरा લઈ લો પાનની ઉપર એક સોપારી છે તો સોપારી લઈ લો પાનની ઉપર है ना पानी छाटवा ઉપર ओम नाभ्या आसेदंतरिक्षगुं शीर्ष्णौ उद्यौहौ समवर्तत अभ्यां भूमिरज संस्रोता तथा लोकां अकल्पयन्ना इदं पूजी फलतांबूल पूर्वकं नैवेद्यं निवेदयामि समर्पयामि जमारो ओम प्राणाय ओम अपानाय ओम व्यानाय ओम दानाय ओम समानाय स्वाहा पानी तांबे अंदर ओम मध्य मध्य पानीं जलं समर्पयामि उत्तरापोषणं समर्पयामि हस्त प्रक्षालनं समर्पयामि मुख प्रक्षालनं समर्पयामि करद्वर्णार्थे गंधं समर्पयामि थोड़ो चोखा लेने भगवान ने ऊपर छाटे दो ओम हिरण्यगर्भ गर्भस्थं हेमबीजं विभावसो अनंत पुण्य फलतः अतः शांति प्रयच्छामि इदं धर्म दक्षिणार्थे अक्षतान समर्पयामि अभी हाथ जोड़े नेत्रण प्रदक्षिणा ओम जानिकानि च पापानि जन्मान्तराकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणा पदे पदे इदं मंत्र प्रदक्षिणां समर्पयामि मंत्र प्रदक्षिणान्ते हाथ में फूल चोखा लेने भगवान ने नमस्कार कर रखो ओम अमोघं पुंडरीकाक्षं नृसिंहं दैत्यशूदनं ऋषिकेशं जगन्नाथं भागीशं वरदायकं गुणत्रयं गुणातीतं गोविंदं गरुड़ध्वजं जनार्दनं जनानंदं जानकी वल्लभं जयं प्रणमामि सदा सत्य नारायण मतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते विविधा आपस्सु दुष्टेषु तथा अन्येषु अपि च भयं नामानि एतानि संकीर्त्य ईप्सितं फलमाप्नुयात् श्री सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया च ततो विश्वं जेन तस्मै नमो नमः तजा श्री स्वयं सुकृतिनां भवनेषु लक्ष्मी पापात्मानां कृतदेयां हृदये सुबुद्धि श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवी विश्वम् ओम
भगवते श्री सत्यदेवाय नमः। ओम महालक्ष्मी सहिताय भगवते श्री सत्यदेवाय नमः। प्रार्थना पूर्वक नमस्कारान् समर्पयामि। अनेन कृतेन पूजनेन भगवान श्री सत्यनारायण देवता प्रियतां नमः नमः। बोल श्री सत्यदेव भगवान की जय जय। कथा। Now take one flower petal because we sponsored. ओम नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत। अथ श्री सत्यनारायण प्रतिष्ठायां प्रथमोऽध्यायः। सुवाच एकदानीं शारण्ये ऋषयः शौनकादयः प्रमुच्छर्मुनियः सर्वे सूतं पौराणिकं खलु। ऋषयः ऊचुः व्रतेन तपसा किं वा प्राप्स्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामुने। सुतुवाच नारदेनैव सम्पृष्टो भगवान् कमलापति सुरसैजथैवाह तस्ध्वं समाहिताः। A story of Lord Sri Satyanarayan Bhagwan, chapter 1. Once upon a time, while traveling the three worlds, Yogi Raj Narad Muni reached Mrityu Loka. आपको पढ़नी है? Can you read it? I can read it in English, but not in my Sanskrit. No, this is English. Oh yeah. उनको भेजिए। अच्छा वहीं बैठनी है, चेयर पे बैठ जाओ, आराम से चेयर पे बैठो। मैं आपको बोल रहा हूँ, आप उनको बोल रहे हो। Once upon a time, while traveling the three worlds, Yogiraj Narad Muni reached Mrityulok, planet Earth. He saw the human beings suffering immensely. He visited the abode of Lord Vishnu, who alone can relieve the mankind from the sufferings. There he met the Almighty Lord Vishnu with four arms, having Shankha, Chakra, Gada, and Padma, wearing Tulsi Mala in his neck. He started to pray and request, "O Lord, you are the supreme power. Nothing can touch you, not even wind or mind can get to you. Your power is limitless. You know everything. You help your devotees to overcome their sufferings and sorrows." Hearing all the pleading of Sadhu Narad Muni, the Almighty Supreme Lord Vishnu, knowing everything, asked Narad Muni, "O Narad, why have you come to meet come to me, and what do you want from me? Tell me, I want to hear the same from you." Yogiraj Narad Muni replied, "O Lord, I just went to Mrityulok, where I saw all kinds of human beings suffering in sorrow due to their previous karma. O Lord, the Almighty, is there no way that their sufferings become less, or is it possible that they get complete moksha from their suffering? If so, please let us know." The Lord at once replied, "O Narad, you have asked a very good question for the benefit of all humankind. To free mankind from all sufferings and to ultimately reach heaven, there is one word. And today I'll tell you all about it. Anyone who does Sri Satyanarayan's worth and puja in the right way will get all the pleasures on earth and will reach his goal." Yogiraj Narad Muni then asked, "O Lord, has anyone kept this fast before? This work is done on which day and how exactly is it done? Please do let us know all the details." Whosoever does Bhagwan Sri Satyanarayan's Katha and with Brahmin and with his family with full rights will be relieved of his sufferings and sorrows, will be bestowed with increase in wealth and wisdom, will be blessed with children, get overall victory and increased devotion. For this prayer, one requires ripe bananas, ghee, milk, and churi. After the prayer, all
present must have the prasad and then take their meals together and then sing, praise, and chant mantras of Lord Satyanarayana. And by doing so, their wishes will be fulfilled. This birth is in Kali Yuga gives the boon very quickly. This chapter of Lord Sri Satyanarayana Swami is over. It is a Askanda Purane Reva Khande Sri Satyanarayana Vrtayam Pramo Adhyaya. Lord Sri Satyanarayana Bhagwan ki jai. Now take another flower in your hand. Now chapter second. अथान्य संप्रभक्षामि कथम ये पुराद्याः कश्चित् काशीपुरे रम्ये ह्यात विप्रोति निर्धनः क्षत्रियाभ्यां व्याकुलो भूत्वा नित्यं ब्राह्मण भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मण प्रियः. Now chapter 2. Go ahead. Chapter 2. The Lord said, O Narad, now I'll tell you about the first person who did this fast. In a place named Sundar Kashipur, there used to live a very innocent Brahmin. In hunger and thirst, he used to roam for his daily bread. When the loving Lord saw the Brahmin in sorrow and begging daily, he took disguise of an old Brahmin and asked him, "Oh dear, why are you so sad? Please tell me all about your difficulties. Is there any way I can help you out?" And the Brahmin told the Lord, "I am a poor Brahmin and I roam daily for the bread. Do you know if there is any way to come out of all this sorrow?" The old Brahmin said, "Lord Satyanarayan grants all the wishes of all the people. Dear Brahmin, that is why if you pray to him and keep his fast, so fast you will overcome all your sorrows and gain moksha." After telling him all the details of the prayer and the fast, and the old Brahmin, that is Lord, disappeared. The Brahmin couldn't sleep that night. He kept thinking of the fast and the prayer which the Lord had asked him to do. In the morning, he woke up with the thought that anyhow he must do the prayer and went out for his viksha. On that day, the Brahmin got a lot of money from which he bought all the necessary things for the prayer, called his family, and did Lord Satyanarayan's prayer. By doing so, the Brahmin overcome all his sorrows and became rich. From that time onwards, he used to do the prayers every month without fail. In this way, whoever does Lord Satyanarayan's prayer will get moksha. Anyone on the earth does the prayer will be relieved from all sorrows. When Narad Muni noticed that the people on the earth were eager to know about the other people who kept his fast, he narrated another story. The same Brahmin, now a rich person, used to do the prayer every month without fail with his family. Once he was doing his prayer, a woodcutter passed from there. After keeping the bundle of wood outside Brahmin's house, he went in for some water. The thirsty woodcutter saw the Brahmin doing his prayers. He bowed down to the Brahmin and asked him, "O Brahmin, what are you doing? Please tell me all about it." The Brahmin replied, "To grant all the wishes of human beings, this fast and prayer is useful. I have acquired all the wealth and fame by doing this prayer of Lord Satyanarayan. After hearing about the prayer and drinking that water, the woodcutter felt happy. He ate the prasad and left for his house. Thinking of Lord Satyanarayan in his mind, he said, "Whatever today I get from selling the woods, I'll also do this prayer." So, thinking, he kept the bundle of wood on his head and left homewards. On the way home, he went roaming in Sundarnagar for selling the wood.
On that day, he got 4 times more money than usual for the wood. Feeling happy, he went and bought all the necessary things for the prayers, that is, ripe bananas, sugar, ghee, wheat, flour, etc., and proceeded homewards. On reaching his house and after cleaning it, he called his family and did the prayer with due respect. The reward of the fast was that he became rich and had all the prayers of life on this earth, and in the end of his life, he went to heaven. This This chapter chapter. of Lord Sri Satyanarayana Swami is over. It is Skanda Purane Reva Khande Sri Satyanarayana Pratithayam Dutiyo Adhyayah Boध Sri Satyadeva Bhagavan Ki Jai Atha Tritiyo Adhyayah. Now chapter 3. पुराचा उल्काम को नाम निर्पासिन महामति जितेंद्रिय सत्यवादी जजो देवालयं प्रति दिने दिने धनं दत्त्वा द्विजान संतोषयत सुधीः. Now chapter 3. Go ahead. Again, take it. Sadguru Narayan said, "Oh dear people, now let me tell you another story. There was a king named Ulkamuk. He was very wise. He would go daily to the temple and give donation to the Brahmins. His wife was a pious and beautiful lady. At the banks of Madhushala river, one day when they were doing Lord Sri Satyanarayan's prayer, a wealthy businessman was passing from there. He anchored his boat and went up to the king and asked him, "O king, what are you doing with so much bhakti? I wish to know, please tell me all about it." The king replied, "O merchant, I am praying to the great Almighty, the boon giver, Lord Satyanarayan ji, for a son." The merchant, on hearing this, requested the king to tell him all about the fast and prayer, as he was childless too. The king told him the full details of the prayer and fast. After hearing all the details, he decided in his mind to keep this fast. The merchant then left homeward. On reaching home, he told his wife Lilavati all about the fast and prayer and said, "We will do this fast when we get a child." One day, with the grace of Lord Satyanarayan ji, his wife became pregnant. In 10 months' time, she gave birth to a beautiful daughter. They named her Kalavati. Days passed by. One day, Lilavati slowly and sweetly reminded her husband about the prayer and fast and requested him to fulfill his promise. The merchant told his wife that during the time of Kalavati's wedding, it would be easy to observe the same. At that moment, he was busy in his business. So, saying he left for his business trip to various villages. Kalavati grew up to a beautiful girl. When the merchant saw that his daughter was of marriageable age, he called the matchmaker and requested him to search an equal match for his daughter. Hearing the merchant's request, the matchmaker reached Kanchannagar. From there, he brought the proposal of a young handsome boy. The merchant liked the proposal, for the boy he had all the good qualities too. He then spoke to the boy's parents and fixed his daughter's marriage. The marriage was done with all the religious ceremony and rituals. Unfortunately, the merchant forgot all about his promise to do Lord Satyanarayan's prayer and fast. The Lord got angry at the false promise made by the merchant. The merchant, after a few days, left for his business trip with his son-in-law. They anchored their boat in a beautiful village named Ratnapur. In those days, King Chandraketu used to rule the village. The Lord was angry with the merchant for the false promise made by him, and so he wanted to teach him a lesson. One day, the thieves robbed the wealth of a king, and they went and stayed where the merchant was staying. Seeing the guards following them, they left all the loot over there where the merchant was staying and hid themselves.
When the guards reached the merchant's place, they saw all the king's wealth. Thinking them to be robbers, they handcuffed the merchant and his son in law and took them to the king and told him that they were responsible for the theft. The king, without questioning or listening to them, ordered to put them in a dark cell. Due to Lord Satyanarayan's Maya, nobody heard them. Even their wealth was confiscated by the king. At the merchant's house, the thieves robbed all their wealth, and his wife and daughter had to beg for their daily bread. One day, begging for food, Kalavati reached to a Brahmin's house where at that time Lord Satyanarayan's puja was going on. After listening to the prayer and taking the prasad, she left for home. By that time, it had become dark. Lilavati was worried. She asked her daughter Kalavati, "Why are you so late?" To which Kalavati told her mother, "Oh, mother, today in Brahmin's house I heard a prayer. By doing this prayer and fast, all your wishes get fulfilled." On hearing this, Lilavati started doing all the preparations for the prayer of Lord Satyanarayan. She did the fast and prayer and asked the Lord for forgiveness and prayed that her husband and her son in law should return home safely. Lord Satyanarayan was pleased with the prayer and the fast. One day, he told King Chandraketu in his dream, "O king, you must release the merchants and his son in law from the dark cell tomorrow morning. Give them their wealth and set them free. If you do not do so, your kingdom will be destroyed." In the morning, the king called the court people and told them about the dream. The court people, after hearing about the dream, came to the conclusion to free the merchant and his son-in-law. They asked the guards to bring the prisoners from the dark cell. King Chandraketu gave them good clothes and their wealth, and plus some more, and set them free. The king told them that due to their wrongdoings, they had to undergo this suffering. But now there was nothing to fear, and they could go home. They bowed down to the king and left homewards. This chapter of Lord Satyanarayan is over. Om Shri Satyanarayana Deva Ki Jai. Now chapter 4. Yatra to कृतवान् साधुर् मङ्गलायन पूर्विकां ब्राह्मणेभ्यो धनं दत्त्वा ददातु नगरं जजौ कियन्तुरे कृते साधो सत्यनारायणः प्रभो जिज्ञासां कृतवान् साधौ किमस्ति तरणौ तव. Now chapter 4. Suji said, the merchant prayed first and then gave some wealth to the Brahmin before starting his journey homewards. When they went a little further, Lord Satyanarayan wanted to test them. He took the disguise of an old man and went up to the merchant and asked him, "What is in your boat? Give me little from there." In his ego and pride, the merchant replied, "Oh, old man, we have nothing in our boat except hay and leaves." On hearing such harsh words of the merchant, the Lord said, "Your words will be true." So saying, he went from there and sat on the bank of the river. When the Lord went away, the boat started to rise higher in the water. The merchant was surprised at this. When he went to check in the boat, he saw that his boat was filled with leaves and hay only. Seeing this, he fainted. When he came to his senses, he was very much worried. He said, "How could this happen?" At this, his son-in-law told him, "Do not cry over this. All has happened because you spoke harshly to the old man and lied to him. Still, Nothing is lost. Still, nothing is lost. You could go back to him and ask for forgiveness, and he will set everything right." The merchant, after hearing the words of his son-in-law, went in search of the old man. He bowed down before him and with respect said, "O Lord, please forgive me for the false, harsh words that I have spoken to you." So saying, he bowed down with tears of sorrow in his eyes. When the Lord saw the merchant in a state of sorrowness and crying for forgiveness, he said, "Do not cry. Please listen to me. O foolish person, due to your false promise,
You have seen all his sorrow and suffering. On hearing the Lord say this, the merchant said, O Lord, nobody can recognize your Maya. Not even gods or Brahmins know your ways and forms. I promise that I'll pray to you. So saying, he asked for forgiveness. He said, Please forgive me and let my boat be filled with wells once again like before. On hearing the merchant's word filled with bhakti, the Lord was happy and he fulfilled his wish. When the merchant mounted his boat and saw it full with wealth again, he thanked the Lord and said, With Lord Satyanarayan's grace, my wish is fulfilled. When I reach home, I will do his prayer and fast. So saying, he left homewards. When the merchant saw that his hometown Ratnapur is nearing, he sent a messenger in advance to his house to inform his wife and daughter of his homecoming. The messenger, on reaching the merchant's house, bowed down to the merchant's wife and gave them the most awaited news that the merchant and his son-in-law have reached Akanpur. Leelavati had just finished doing a Satyanarayana Puja. She told her daughter to finish doing the prayer and then come and receive her husband and her father. Kalavati finished doing it quickly and without taking the prasad, left to meet her husband. The Lord got angry at her behavior, so he drowned her husband with the boat. When Kalavati did not see her husband, she was shocked and she fainted on the floor. On seeing his daughter in this state of affairs and the sudden disappearance of the boat, the merchant was shocked. He prayed to Lord Satyanarayan, asked him for forgiveness, and prayed to the Lord to take him out of this difficulty. The Lord then made an announcement. O merchant, your daughter, in a hurry to meet her husband, has left my prasad. Hence, you cannot see her husband. Now, when she goes back and takes the prasad with due respect and then returns, only then she will see her husband. On hearing the voice, Kalavati ran home, ate the prasad, and came back and met her husband. When the merchant saw this, he was very happy. The merchant then did Lord Satyanarayan's prayers and fast with his family every month. Finally, he had all the pleasures of life, and after death, he went to heaven. This chapter of Lord Sri Satyanarayan Swami is over in the Purane Reva Khande. Sri Satyanarayan Prathayam Chaturthodhyaya. बोले श्री सत्यदेव भगवान की जय. अथ पंचमोध्याय सुरुवाच. Suji said, "O people, listen further to another story. A king named Tundardhoj was famous for his generosity to his subjects, but he had to suffer a lot due to disrespect he had shown to the prayer of Lord Sri Satyanarayana Ji and his prasad, which he did not accept when it was offered to him. One day, when hunting in a forest, he sat down under a tree. There he saw a few villagers doing the prayer of Lord Sri Satyanarayana Ji. The king saw all this, but due to his false ego, neither did he join them nor bow down to the idol of the Lord. When the villagers gave him the prasad, he did not accept it and went away from there. So when the king reached his kingdom, he saw that everything was destroyed and all his 100 sons were lying dead on the floor. The king realized that this had happened all due to his false ego. So thinking, he started walking towards the place where the villagers were doing their prayers. There with them, he did the prayers of Lord Sri Satyanarayan Ji and had the prasad and charnamrita and put it in all his sons' mouth. By doing this, all his sons became all right. He got back all his wealth and comforts of life, and finally, in the end, after he died, he went to heaven. Anybody who keeps this fast with full faith and recite the prayers of Lord Sri Satyanarayan Ji, all his wishes will be fulfilled. With the grace of the Lord, he will get eternity. The wealthless will receive wealth and will go to heaven and finally will come out of the circle of the birth and death. In this way, whoever does Lord Sri Satyanarayana's prayer will be free from all sorrows and will ultimately reach heaven and get moksha. This chapter of Lord Sri Satyanarayana Swami is over. It is Sri Skanda Purane Reva Khande Sri Satyanarayana Pratikatayam Panchamo Dhyaya. Bol Sri Satyadeva Bhagavan Ki. Achyutam Keshavam Ramanarayanam Krishna Damodaram Vasudevam Bhaje
श्रीधरं माधवं श्रीगोपिकावल्लभं जानकी नायकं श्रीरामचन्द्रं भजे। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। बोल श्री सत्यदेव भगवान की जय। नारायण देव दयाळु प्रभु सत्यनारायण देव દૂધનો તો કંસાર કર્યો છે, દૂધનો તો કંસાર કર્યો છે, આરોગ્ય સત્ય દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। સ્વાદિષ્ટ સુંદર મેવો સુધાર્યો, સ્વાદિષ્ટ સુંદર મેવો સુધાર્યો, વાલ ધરીને વિવેક દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। મંડપ રચ્યો શોભિત સારો, મંડપ રચ્યો શોભિત સારો, પુષ્પ સુગંધીને દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। ભક્તાદીન પ્રભુ આપ કહેવાણા, ભક્તાદીન પ્રભુ આપ કહેવાણા, ભક્તો કરે નિત્ય સેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। કલયુગે તમો સત્ય કહેવાણા, કલયુગે તમો સત્ય કહેવાણા, કરો છો કુશળ છે દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। દાસના દાસની એવી વિનંતી, દાસના દાસની એવી વિનંતી, વ્રત કરેલું બહુ છે દયાળુ પ્રભુ સત્યનારાયણ દેવ, સત્યનારાયણ દેવ દયાળુ પ્રભુ સત્યનારાયણ દેવ। શ્રી સત્યનારાયણ દેવ કી જય। હવે આરતી કરીએ. So all the sponsors, puja participants, please come here in the prayer hall. And આજે હંસાબેન ને તપસ્યા કરાય અમે. હા કલ સારી રખો આરતી પછી હંસાબેન પછી આગળ
ॐ इदगुं हविः प्रजननं मे सुदसवीरगुं सर्वगणगुं स्वस्ताये आत्मसानि प्रजा सानि पशु सानि लोक सन्न्यभयसानि अग्निं प्रजां बहुलां मे गर्भोत्पन्नं पयोरे पुष्मात् भक्ता ॐ जय जगदीश हरे स्वामी जय जगदीश हरे भक्तजनों के संकटनाशनों के संकटहरने दूर करे। ओम जय जगदीश हरे ओम नामे फलहारी दुख बिन से मन का स्वामी दुख बिन से मन का सुख संपत्ति घर आवे सुख संपत्ति घर आवे जगदीश हरे मात पिता तुम मेरे शरण पड़ू मैं किसकी स्वामी शरण पड़ू मैं किसकी तुम बिना और न दूजा प्रभु बिना और न दूजा आस करूं मैं किसकी ओम जय जगदीश हरे तुम पूर्ण परमात्मा तुम अंतर्यामी स्वामी तुम अंतर्यामी तार ब्रह्म परमेश्वर तार ब्रह्म परमेश्वर तुम सबके स्वामी ओम जय जगदीश हरे तुम करुणा के सागर तुम पालन करता स्वामी तुम पालन करता मेरे मूर्ख फल स्वामी मैं सेवक तुम स्वामी करो करना ओम जय जगदीश हरे तुम भोले खगोश सबके प्राणपति हम सबके प्राणपति शरीर मिलो दयामय शरीर मिलो दयामय तुमको मैं तुम ओम जय जगदीश हरे दीनबंधु दुःखहर्ता तुम रक्षक मेरे हम तुम रक्षक मेरे अपने हाथ उठाओ करुणा हस्त बढ़ाओ ओम जय जगदीश हरे विषय विकार मिटाओ पाप हरो देवा पाप हरो देवा सदा भक्ति बढ़ाओ सदा प्रेम बढ़ाओ संतन की सेवा ओम जय जगदीश हरे मन धन सब कुछ है तेरा मन सब कुछ है तेरा तेरा तुझको अर्पण तेरा तुझको अर्पण प्याला दे मेरा ओम जय जगदीश हरे ओम जय जगदीश हरे स्वामी जय जगदीश हरे सजनों के सजनों के संग दूर करे ओम जय जगदीश हरे
ओम स्वाहाय स्वाहा ओम स्वाहावतु सनो भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 ओम पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 ओम श्री गणपति महाराज की जय श्री पवन सुत हनुमान की, श्री अम्बे माता की, श्री बालकृष्ण लाल की, श्री राजधरण की, श्री राधा कृष्ण भगवान की, श्री श्याम रामचंद्र भगवान की, श्री सत्यनारायण देव की, श्री उमापति महादेव की। हर नमः पार्वती पतये हर हर महादेव। Thank you, everyone. Please take prasad. Aarti first, and we have today Mahaprasad at the dining hall. And Sarad Punam Garba we have at ICC on Friday. And on Saturday morning at sharp 10 o'clock, we have Sundarakand here in the temple. And afternoon, 3 o'clock onwards, we have Ramayana play and the Ravan Dahan program at ICC. And on Sunday, we have Karva Chauth. So Sunday, Karva Chauth schedule is 3 o'clock, 4 o'clock, and 5 o'clock. So we have 3 batches for the Karva Chauth. Thank you. તમારા જે તમારી થાળીનો પ્રસાદ છે તમારી તો તમને ખબર છે આ બાજુ છે, આ બાજુ છે. જોડ લઈએ રે હલો હલો એ તો મેં આમાં મૂકી લઈશ ઈમેલ છે ના મેં એડ્રેસ આપું લઉં બને ઉપર છે ને ઈમેલ કરી તમારે રિસીપ્ટ આ નીચે જાવ છો તો આ લેતા જાવ પ્રસાદ છે નીચે જાવ ઇન્દુબેન નીચે ગયા Online devotees, please take online live Aarti. Thank you. ચાલો નીચે લઈ જઈએ પ્રસાદ નીચે